सर्वेभ्यः लघुसिद्धान्तकौमुद्याः द्वितीयभागे अस्मिन् पञ्चमे वाग्वर्धिनी वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अष्टाध्याय्याः आरम्भं कुर्मः। आदौ 40 सूत्राणि एकवारं पठामः। पार्वती भगिनी। हरि ओम भगिनी। हाँ, नमस्ते भगिनी। वृद्धिरादै हाँ भगिनी वदतु। वृद्धिरादै अदें गुणः इको गुणवृद्धि अनो अनधातु लोप अर्धधातुके निति च दीधि वे वीटां हलोऽनन्तरा संयोगः मुखनासिका वचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाझलौ ईदूदे द्विवचनं प्रगृह्यम् अधसोमात् शे निपातये का जना ओत् सम्बुद्धौ शाकल्यस्येतावनर्षे उयः ईदूतौ च सप्तम्यर्थे दाधाग्वदाप् आद्यन्तवदे कस्मिन् तदप्तमपौगः बहुगणवतुडति संख्या श्नान्ता षट् डति च तक्तवतु निष्ठा सर्वादीनि सर्वनामानि विभाषा दिक्समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषा जसि प्रथमचरमतयाल्पार्धक कतिपयनेमाश्च पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायामसंख्यायां स्वमज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंयानयोः स्वरादिनिपातमव्ययम् तद्वितश्च सर्वविभक्तिः कृन्मेजन्तः त्वातो सुङ्कसुनः अव्ययी भावश्च। सम्यक्। कुत्रचित् महाप्राणेषु किञ्चिदवधानं दातुं शक्यते। तरप्तमपौ घः इत्यादिषु सम्यक्। धन्यवादः। 41 तः 61 पर्यन्तं सुगन्ध। नमस्ते। अव्ययी भावश्च श्री सर्वनामस्थानं सुडनपुंसकस्य न वेति विभाषा इज्ञणः सम्प्रसारणम् आद्यन्तौ टकितौ विदचोन्त्यात् परः ये च इघ्रस्वादेशे षष्ठी स्थाने योगा स्थानेन्तरतमः उरण्ड्रपरः अलोन्त्यस्य निच्च आदेः परस्य अनेकाल्शित् सर्वस्य स्थानिवदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ न पदान्तद्विर्वचनवरे यलोप स्वर सवर्णानुस्वार दीर्घ जश्च विदिशो द्विर्वचनेचि अदर्शनल्लोपः प्रत्ययस्य लुक्ष्लुलुपः प्रत्ययलोपे प्रत्ययलक्षणम्। तत्पर्यन्तमेव पठितमस्ति। सम्यक्, धन्यवादाः। अग्रे वासुदेवन महोदय। वासुदेवन महोदय, unmute yourself please.
शाम्भवी भगिनी भगिनी अहं न सिद्धः भगिनी। चिन्ता नास्ति। शाम्भवी भगिनी भगिनी शृणोति वा? अव्ययीभावश्च श्रीसर्वनामस्थानं सुड्नपुंसकस्य न वेति विभाषा इज्ञणः सम्प्रसारणम् आद्यन्तौ टकितौ मिदचोन्त्यात् परः एच इघ्रस्वादेशे षष्ठीस्थाने योगा स्थानेन्तरतमः उरण् रपरः अलोन्त्यस्य नीच् आदेः परस्य अनेकाल्शित् सर्वस्य स्थानिवदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ न पदान्ताद्विर्वचनवरे वरेयलोपस्वरसवर्णानुस्वार दीर्घजश्चर्विधिषु द्विर्वचनेचि अदर्शनं लोपः प्रत्ययस्य लुक्ष्लुलुपः। सम्यक्, धन्यवादः। विद्या भगिनी नमस्ते भगिनी। वदतु। अव्ययीभावश्च शिसर्वनामस्थानं सुडनपुंसकस्य न वेति विभाषा इज्ञणः सम्प्रसारणम् आद्यन्तौ टकितौ मिदचोन्त्यात् परः एच इघ्रस्वादेशे षष्ठीस्थाने योगा स्थानेन्तरतमः उरण्ड्रपरः अलोन्तस्य ङिच्छ आदेः परस्य अनेकाल्शित् सर्व अलोन्त्यस्य अलोन्त्यस्य ङिच्छ आदेः परस्य अनेकाल्शित् सर्वस्य स्थानिवदादेशौ नल्विधौ अचः परस्मिन् पूर्वविधौ न पदान्तद्विर्वचनवरे यलोप स्वरसवर्णानुस्वार दीर्घचश्चर्विदिषु द्विर्वचनेचि अदर्शनं लोपः प्रत्ययस्य लुक्षुलुपः। सम्यक् उक्तम्। तत्र न पदान्तसूत्रं पाठनीयम् इति केनचित् प्रार्थ्यते। अहं वदामि, अनुवदति वा भगिनि? न पदान्त द्विवारं न पदान्त द्विर्वचन वरे यलोप स्वरसवर्ण अनुस्वार दीर्घ जश्चर्विधिषु न पदान्तद्विर्वचन वरे यलोपस्वर सवर्णानुस्वार दीर्घजश्चर्विधिषु न पदान्तद्विर्वचन वरे यलोपस्वर स्वरसवर्णानुस्वार दीर्घजश्चर्विधिषु न पदान्तद्विर्वचन वरे यलोप स्वर सवर्णानुस्वार दीर्घजश्चर्विधिषु न पदान्त
वरेयलोप न पदान्तद्विर्वचन वरेयलोप स्वरसवर्णानुस्वार दीर्घजश्चर्विधिषु न पदान्तद्विर्वचन वरेयलोप स्वरसवर्णानुस्वार दीर्घजश्चर्विधिषु। सम्यक्, धन्यवादाः। धन्यवादः। अग्रे लघुकौमुदी मैथिली भगिनी। नमस्कार भगिनी। एवं विश्वादयोऽप्यदन्ताः उभशब्दो नित्यं द्विवचनान्तः उभौ उभौ उभाभ्याम् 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 उभयोः उभयोः तस्येह पाठो कर्जतः उभयशब्दस्य द्विवचनं पाठः अकजर्थः तस्येह पाठो पाठ अकर्जतः तस्येह पाठ अकर्जर्थः तस्येह पाठ अकर्जतः उभयशब्दस्य द्विवचनं नास्ति उभयः उभये उभयम् उभयः उभये उभयम् उभयान् उभयेन उभयैः उभयस्मै उभयेभ्यः उभयस्मात् उभयेभ्यः उभयस्य उभयेषाम् उभयस्मिन् उभयेषु डतरडतमौ प्रत्ययौ प्रत्ययग्रहणे तदन्तग्रहणमिति तदन्ताग्राह्याः नेम इत्यर्थे समः सर्वपर्यायस्तुल्यपर्यायस्तु न यथा संख्यमनुदेशः समानामिति ज्ञापकात्। सम्यक्, धन्यवादः। भवानी भगिनी। नमस्ते भगिनी, श्रूयते वा? एवं विश्वादयोऽपि अदन्ताः उभशब्दे नित्यं द्विवचनान्तः उभौ उभौ उभाभ्याम् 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 उभयोः उभयोः तस्येह पाठः अकजर्थः उभयशब्दस्य द्विवचनं नास्ति उभयः उभये उभयम् उभयान् उभयेन उभयैः उभयस्मै उभयेभ्यः उभयस्मात् उभयेभ्यः उभयस्य उभयेषाम् उभयस्मिन् उभयेषु डतरडतमौ प्रत्ययौ प्रत्ययग्रहणे तदन्तग्रहणमिति तदन्ताग्राह्याः नेम इत्यर्थे समः सर्वपर्यायः तुल्यपर्यायः तु न यथा संख्यामनुदेशः समानामिति ज्ञापकात्। धन्यवादः। अन्तिमवारं सन्ध्या भगिनी। नमस्ते भगिनी। एवं विश्वादयो अपि अदन्ताः उभशब्दो नित्यं द्विवचनान्तः उभौ उभौ उभाभ्याम् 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 उभयोः उभयोः तस्येह पाठः अकजर्थः उभयशब्दस्य द्विवचनं नास्ति उभयः उभये उभयम् उभयान् उभयेन उभयैः उभयस्मै उभयेभ्यः उभयस्मात् उभयेभ्यः उभयस्य उभयेषाम् उभयस्मिन् उभयेषु डतरडतमौ प्रत्ययौ प्रत्ययग्रहणे तदन्तग्रहणमिति तदन्ताग्राह्याः नेम इत्यर्थे समः सर्वपर्यायस्तुल्यपर्यायस्तु न यथा संख्यमनुदेशः समानामिति ज्ञापकात्। सम्यक्, धन्यवादः। गतसप्ताहे अधीतस्य भागस्य सारांशरूपेण किञ्चित् पश्यामः। अस्य अध्यायस्य मुख्यः अंशः अस्ति सर्वादिगणः। विशिष्य सर्वादिगणे ये अदन्ताः शब्दाः सन्ति तेषां रूपाणि कथं भवन्ति, तेषाम् अर्थः कथं भवति, प्रयोगः कथं भवति इति ज्ञातुं वयं प्रवृत्ताः। गतसप्ताहस्य भागे
सर्वशब्दः दृष्टः, सर्वशब्दस्य रूपाणि कथं भवन्ति इत्यादि। अस्मिन् सप्ताहे तु अन्ये ये अदन्तशब्दाः, अत्र नीलवर्णेन ये शब्दाः चिह्निताः ते सर्वे अपि अदन्ताः भवन्ति। 23 शब्दाः तादृशाः सन्ति, तेषां विषये अस्माभिः ज्ञायमानम् अस्ति। तत्र विश्व शब्दः आदौ दृष्टः, सर्वाणि रूपाणि, अत्र विश्व, उभय, डतर, डतम, अन्य, अन्यतर, इतर, त्व, सम, सिम, एक, एतेषां सर्वेषामपि शब्दानां रूपाणि सर्वशब्दवदेव भवन्ति। तत्र रूपे कोऽपि विशेषः नास्ति। सर्वाणि रूपाणि सर्वशब्दवदेव भवन्ति इत्युक्ते किं? जस् प्रत्यये परे जसषि. So all the sarvanama karyas apply to all these words, right? So what are the sarvanama karyas? The moment we say sarvanama in Subanta Prakarana, we have to think of 4 sutras, 5 pratyayas. Jasashi sarvanamnasmai nasinyoho smatsminau ami sarvanamnas sute. So these are the 4 sutras which operate based on sarvanama samya, because of which in 5 pratyayas, jas, nye, ngasi, ni and am, the rupas will be different from Rama Shabda. Right? So in that aspect, all these words directly follow Sarva Shabda, with no deviations at all. So what we need to know in them is only about their artha, and in the context of Ubha and Ubhaya, there is a Vachana Vishesha, that's all. So Vishwa means all. In Sarvadigana, that is, the Sarvanama Samnya applies only when it means all. So Sarva, Vishwa, and then again Sama and Sima, all these are synonyms. They mean everybody or all. Similarly, Anya, Anyatara, Itara and Tva are synonyms. They mean others. Datara and Datama, as I said, they are pratyayas. So there are 4 words each. There are 4 Datara pratyayanta words: Katara, Yatara, Tatara and Ekatara. Similarly, there are 4 Datama pratyayanta words which are Katama, Tatama, Yatama and Ekatama. So all these words have form similar to Sarva Shabda. Coming to Ubha and Ubhaya, so there is a very special thing there. Both of them refer to 2 things, right? So Ubha and Ubhaya. Ubhaya is actually derived from Ubha, so it carries a similar meaning. However, in Prayoga, the Vishesha we see is that in the language, Ubha Shabda is used only in Dvivachana, which means it refers to 2 individual entities. So Ubhau, Ubhabhyam, Ubhayoho. It has only Dvivachana Prayoga. When we want to refer to a Samudaya, right? So instead of Ubha, there is the option to use Ubhaya in either Ekavachana or Bahuvachana, right? So in Ekavachana, where we have the 2 things which are together expressed as a single entity, right? So they give an example of, say, Ubhayaha Manihi or Ubhayaha Pakshaha. So we recognize that there are 2 aspects, but we are still expressing it as one Samudaya. Like in Sarvaha, in Ubhayaha, we call it as Anudbhuta Avayavaha Samudaya. Whereas the same thing when you are talking about 2 groups, each with multiple entities, we use the Ubhaya Shabda. Put together,
These behave like Sarva Shabda. Just like we have Sarva Shabda in 3 vachanas and 3 vachanas. Similarly, the Ubha in different contexts can be used in 3, but in Dvivachana we use only Ubha, whereas in Ekavachana and Bahuvachana we use Ubhaya. That is the nature of the language, right? So if you ask me why there should not be a Dvivachana for Ubhaya, there is no reason that there shouldn't be. It is just that in the language, Dvivachana is not used. According to most, there are actually some Vaiyakaranas who say that Ubhaya also has Dvivachana, but a majority of them agree that in Dvivachana, the language prefers to use Ubha, whereas in Ekavachana and Bahuvachana, we use Ubhaya. Okay. The other word we saw was Eka. Eka has multiple meanings. We will see that again in Jnanavardhini also today. So when it means one, that is, it indicates singularity, it has only Ekavachana forms. But in some other contexts, it is possible to use other vachanas also. So when it means others, when it means the important things, and so on. In addition, we also saw the 3 Gana Sutras of the Sarvadi Gana. Right? So Purva Paravara Dakshinottara Paradharani Vyavasthayam Asamnyayam. These 7 words, they are included in the Sarvadi Gana with a specific condition, which is Vyavasthayam Asamnyayam. So there are 2 things here. Vyavastha means that you need a point of reference. So when you say Eastern, you always are saying with reference to a particular point. So as we saw in the video, say if you're looking at Chennai, yes, from Delhi you would say that it is a southern city. But if you are staying in Sri Lanka, it is to the north. Right? So without a point of reference, you cannot fix these. That is called Vyavastha. So when they are used in that context, they are Sarvanamas. They can be used in other contexts also. Not all of them maybe, but some of them. As we saw, say Dakshina Shabda, it has a meaning which is skilled or generous and so on. So in such meanings which are not based on a point of reference, it will not behave like a Sarvanama, is one. The second one is if it is a proper name, if it is used to refer conventionally to a particular thing, then also it is not a Sarvanama. Similarly, Sva Shabda is included in the Gana under 2 specific meanings. Sva carries 4 meanings. Atma, oneself. Atmiya, something belonging to oneself. Jnati, relatives. And Dhana, wealth. So in the first 2 senses, Sva is a part of Sarvadigana. So it takes the Sarvanama forms. Antara Shabda is again a word which has multiple meanings. It means in between, it means outside, it means inside. So it is a word which has a lot of meanings. So in 2 specific meanings, it is included in the Sarvadigana. One is Bahir Yoga. It means external or outer. And Upasamvyana, which is a inner layer of cloth, is called Upasamvyana. In these 2 contexts, Antara Shabda is a Sarvanama. Right? So please remember, we have not completed the study of these 9 words. Right? So from Purvapara, Sva and Antara, we have just studied the Gana Sutra, which says that they get Sarvanama Samya, but we still haven't seen the complete forms. In the coming week, you will see that these have something special, right? Nema Shabda also has something special, which we will see in the coming week. So please remember, we are at a midway. We still don't know everything about these. So there are a lot of things that will come in the coming week. For now, we have just seen the Sarvadi Gana itself. Okay.
So based on these, if you have questions, you can ask. Okay, there are a few questions. What is Akriti Ganaha is one question. Ganapathaha iti yada paninina diyate tatra shabdanam avalihi bhavati. Right? So he gives a list of words which are grouped together for a particular karya. Now this list may either be a fixed list or it may be an extendable list. Okay. When I say extendable, it means based on prayoga. Shishta prayogam ashritya tadrishaha anye api shabdaha tasmin gane yojayitum shakyante. केवलम् अस्माभिः न अहम् इच्छामि इति कारणेन न, किन्तु भाषायां शिष्टानां प्रयोगाः सन्ति चेत् केषुचित् गणेषु तादृशाः अन्ये अपि शब्दाः योजयितुं शक्यन्ते. तादृशाः गणाः आकृतिगणाः इति उच्यन्ते. प्रथमभागे अस्माभिः शकन्ध्वादिगणः दृष्टः. शकन्ध्वादिषु पररूपं वाच्यं. शक अन्धुः तत्र वस्तुतः सवर्णदीर्घः भवेत्, किन्तु अनेन वार्तिकेन पररूपं भवति. तस्मिन् गणे शकन्धुः, कर्कन्धुः, कुलटा, सीमन्तः, हलीशा, मनीषा, लाङ्गलेशा, पतञ्जलिः इत्येवं केचन शब्दाः सन्ति. किन्तु गणे ये शब्दाः न सन्ति तादृशाः अपि केचन शब्दाः सन्ति. यथा मार्तण्ड शब्दः अस्ति. मृत अण्ड तत्र पररूपं कृत्वा मृतण्ड इति कृत्वा तस्य अपत्यं मार्तण्डः इति उच्यते. सः शब्दः गणे न पठितः चेदपि शिष्टप्रयोगः अस्ति इति कारणेन गणे योजितः. एतादृशं योजनं सर्वेषु गणेषु कर्तुं न शक्यते, अनुमतिः नास्ति. व्याख्यानादिषु केचन गणाः आकृतिगणाः इति निर्दिष्टाः. Right? So Panini has given this leeway only in some of the ganas. Right? So based on bhashya, based on vyakhyanas, there are some ganas which are classified as akriti gana, where it is possible to add few more words based on usage in the language. किन्तु केचन गणाः तादृशाः सन्ति ये परिगणिताः गणाः. अर्थात् तत्र यावन्तः शब्दाः पाणिनिना निर्दिष्टाः तावन्तः एव शब्दाः भवन्ति, पुनः नूतनशब्दानां योजनं न भवति. तादृशः गणः परिगणितगणः इत्युच्यते. सर्वादिगणः आकृतिगणः नास्ति. It is a fixed, closed group of words, which means that whenever somebody asks which are the sarvanamas, the sarvadis, it is only these. Right? It does not go beyond this. So it is not an akriti gana. No other words are allowed there. Right? Why is sarvau adeshau wrong? Why is sarvau adeshagamau right? So yada sarvashabdasya dvivachane prayogaha kriyate tatra samuhadvayam bhavati. Sarva in dvivachana refers to two groups of things. That is when you get the dvivachana. You are saying all. All means that there are actually multiple entities, but those multiple entities are grouped into two. That is when we can use sarva shabda in dvivachana. For example, we saw sarvau devasurau. There is devaha, there is asuraha. You are taking one group plus one group, which is two. So we would say sarvau devasurau. So wherever there are two groups which are there, we can use a dvivachana. Whereas if there is adeshau, if there are only two adeshau, there is no need to say sarvau adeshau. Okay? There is only one group there. There are lots of adeshas, but there is only one group there. So which doesn't give a context to use dvivachana. Whereas if I say sarvau adesha agamau, there is one group of adeshas, one group of agamas. I am referring to both of them together, and therefore the dvivachana usage is possible. अन्यतम शब्दः दतमान्तः वा
किमर्थम् अन्यतरः एव गणे अस्ति इति प्रश्नः। वस्तुतः अन्यतरशब्दः अन्यतमशब्दः च अव्युत्पन्नशब्दौ इति उच्यते. Even though they appear like datara pratyayanta and datama pratyayanta words, they are not derived that way. We also saw the Tadhita Sutras. Kim yat tadoho. The datara datama are given only for kim yat tat and eka cha pracham. No other words get datara datama. So anyatara anyatama are not datara datama pratyayanta words. They are classified as avyutpanna, underived words. Among them, anyatara is a part of the gana, so it is a sarvanama. Anyatama is not a part of the gana, and therefore it does not have sarvanama samya. It behaves like Rama Shabda. They mean one. Anyatamaha means one of many. Say Dasharathasya putreshu Shatrughnaha anyatamaha ityadi. विश्व इति शब्दस्य सर्वार्थकप्रयोगः गणसूत्ररूपेण किमर्थं न निर्मितम् इति कश्चित् प्रश्नः अस्ति. प्रश्नस्य आशयः तु यथा स्व इत्यस्य अर्थविशेषे सर्वनामसंज्ञा उक्ता, एवं विश्व इत्यस्यापि अर्थविशेषे सर्वनामसंज्ञा इत्येतदर्थं किमर्थं गणसूत्रं नास्ति इति. वस्तुतः अत्र पश्यामः चेत् केवलम् अर्थे विशेषः अस्ति चेत् पाणिनिना सूत्रं न निर्मितमस्ति. यथा तत्र समशब्दः अस्ति, समशब्दस्यापि सर्वार्थकत्वे एव सर्वनामत्वम्, अन्यार्थकत्वे नास्ति. So only when there is a meaning difference, Panini has not done a Ganasutra. अर्थः तु प्रयोगतः ज्ञायते इति तेन त्यक्तमस्ति. एतानि त्रीणि गणसूत्राणि तेषां रूपे अपि विशेषः अस्ति. वयम् अस्मिन् सप्ताहे पश्यामः. तेषां कृते एव तेन गणसूत्रं निर्मितमस्ति. पश्चिमशब्दः किमर्थं गणसूत्रेण पठितः? सर्वनामसंज्ञा नास्ति. तस्य रूपाणि पश्चिमः, पश्चिमौ, पश्चिमाः, पश्चिमाय इत्येव रूपाणि विद्यन्ते भाषायां. सर्वनामसदृशानि रूपाणि न सन्ति. अतः सः गणे न पठितः. नेमशब्दस्यापि सर्वशब्दवद् रूपाणि भवन्ति वा इति प्रश्नः. प्रायेण तथा भवन्ति, किन्तु विशेषः अस्ति. अस्मिन् सप्ताहे वयं पठामः. There are some questions about the difference between the Gana Sutra and the same sutra in the Sutra Patha that we will see in this week. So the lessons in this week will take the sutras. We will take this question next week if it is not yet clear by then. What is the meaning of Nema ityardhe? Nema shabdasya ardhaha ityarthaha. Nema iti shabdaha ardhe. Ardham iti ardhaha ityasmin arthe prayujyate ityartha. Nema is in the sense of ardha. Svam and uttaram are in napumsakalinga in the sutra. Is there a reason? Everything is in napumsaka. Sarvadini, purva paravara dakshinottara paradharani, svam antaram samanye napumsakalingam upayuktam asti. अतएव वृत्तौ सर्वादीनि शब्दस्वरूपाणि इति दीयते. एते सर्वे शब्दाः त्रिलिङ्गकाः एव. विशेषणतया लिङ्गत्रये अपि प्रयोगः भवति. सामान्येन नपुंसकलिङ्गे निर्देशः कृतः. So there is a question for Purvadayah to be Sarvanama. Both Vyavasthayam and Asamnyayam have to be satisfied, or is any of them enough? Both conditions have to be satisfied, both Vyavastha and Asamnya. If it is Vyavastha but Samnya, you will not get Sarvanama Samnya. Example is that Uttaraha Kuravaha. If it is not Samnya but still not Vyavastha, then also there is no Sarvanama Samnya. Both of them are needed. Can you please explain Atma and Atmiya with some examples? Didn't I give examples in the video? Not sure. But you can say, for example, Swasmin
Vishwasaha bhavatu. Swasmin is in oneself. So have confidence in yourself. Or swasmai samayaha deyaha. You have to give time for yourself and so on. Whereas when I say, say, ayam swaha syutaha, this is my bag. So it belongs to me. It is not me, but it belongs to me. That is atmiya. So I can say, for example, swasmin syute pustakani sthapayantu. So put your books in your own bags, right? So there the swa is not within yourself. It is in something belonging to you. Neme janadhipaha. Is it sarvanama is a question. There it is actually, what's that? Natvam neme janadhipaha nachaiva na bhavishyamaha sarve natvevaham jatu nasam natvam neme janadhipaha. It's a sandhi there. Na ime neme. It is not nema shabda. Na ime janadhipaha. It was, I was never not there. These janadhipaha, these kings were never not there. So na there is a negation. It is not nema shabda. So ubhaye devasuraha. I am sure Magni means that. So is it udbhuta vayava or anudbhuta? Udbhuta, you are taking the bahuvachana. The bahuvachana is because we are recognizing the multiple entities of devas and asuras. If I say ubhayaha devasuraha, it means that I am taking anudbhuta avayava. In ubhaye, the bahuvachana indicates that the multiple vyaktis are being identified. Ganapathaha ashtadhyayam antarbhavati va iti prashnaha. Ganapatha is like an appendix to Ashtadhyayi. We say Panini has 5 things. So the Ashtadhyayi Sutra Patha, and there are 4 appendices. The Dhatu Patha, Ganapatha, Linganushasanam and Shiksha. So it is considered that all of them are accessory to the study of Ashtadhyayi. They are not a part of the Sutra Patha itself. Okay, I think we can. There are many more questions. There are some questions on Eka which we will see later. The other questions I will take a look. As we said, every week, whatever questions we are unable to answer in class, I am answering it in text and they will be posted in the course page. So even with a class so devoted for questions, there are many, which is good that you think and you ask, but we'll also make time for other activities and we will answer them. Beyond that, if you have any question, please feel free to reach out to me by email or in the future classes. Okay. So we will move now to Vagvardhini. उभय शब्दयोः भेदः. नलिनी भगिनी. उभयोभयो शब्दौ सर्वादिगणे स्तः. सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनामसंज्ञां प्राप्नुतः. उभशब्दः नित्यद्विवचनान्तः. प्रथमा द्वितीया विभक्त्योः उभौ, तृतीया चतुर्थी पञ्चमी विभक्तिषु उभाभ्यां, षष्ठी सप्तमी विभक्त्योः उभयोः इति रूपाणि भवन्ति. उभौ अपि स्वर्गनरकौ अस्माकं मनसि एव विद्यते इति प्रयोगः कर्तुं शक्यते इति चिन्तयामि. सुप्रत्ययानां द्विवचनप्रत्ययेषु सर्वनामसंज्ञाम् आश्रित्य किमपि कार्यं नास्ति. परन्तु अस्य उभशब्दस्य सर्वनामसंज्ञा तु उभकशब्दस्य सिद्ध्यर्थम्. अव्ययसर्वनाम्नाम् अकच् प्राक्तेः सूत्रेण उभशब्दस्य सर्वनामसंज्ञाम् आश्रित्य तस्य टेः अकच् प्रत्ययः विधीयते. उभक इति शब्दः सिद्ध्यति. उभय इति शब्दः उभशब्दात् तयप् प्रत्ययं तदनन्तरम् अयच् आदेशं कृत्वा सिद्ध्यति. उभयशब्दस्य द्विवचनं नास्ति. उभयः उभये, उभयम् उभयान्, उभयेन उभयैः, उभयस्मै उभयेभ्यः.
उभयस्मात् उभयेभ्यः उभयस्य उभयेषाम् उभयस्मिन् उभयेषु इति रूपाणि। उभयस्मात् मार्गात् वाहनानि आगच्छन्ति। तद् प्रयोगः तु सम्यक् वा न? उभये देवासुराः इति प्रयोगः अपि तावदेव। सम्यक् सम्यक् प्रतिपादितं, स्पष्टतया सरलतया विषयाः। अत्र केनचित् पृष्टमासीत् उभयशब्दस्य सिद्धिः कथम् इति। भगिन्या उक्तम्, उभशब्दात् तयप् इति प्रत्ययः क्रियते, तस्य अयच् इति आदेशे कृते उभय इति सिद्ध्यति। पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति गणसूत्रस्य विषये। श्रीनिवासन महोदय। नमस्ते, श्रूयते वा? श्रूयते। सर्वेषां मम प्रणामः। सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनामसंज्ञा विधीयते। तत्र 35 पदानि सन्ति। एतत् सर्वनाम सूत्र आवली अन्तर्भवति एकः गणसूत्र इति रूपेण। एतत् पूर्वपरावर पूर्वपरावर अपर अतर उत्तराणि इति अत्र स्थापितः अस्ति। सूत्रस्य अन्ते किञ्चित् विशेषार्थ आवश्यार्थं गणसूत्ररूपेण स्थापित इति अहं जानाति। पूर्व परावर दक्षिणोत्तरापराधराणि एतानि 7 पदानि एतत् सूत्रे अस्ति। एतत् सूत्रम् अष्टाध्यायी मूलपाठे अपि अस्ति। तत्र किञ्चित् अर्थविशेषः अपि अस्ति इति आचार्येण उक्तं। तद्वयं पुनः पाठनीयाः। एतेषु प्रथमगणसूत्रे पूर्व अवस्थायाम् इति एकं पदम् अस्ति। पूर्वपरावर दक्षिणोत्तर अपराधराणि व्यवस्थायाम् असंज्ञायाम् इति अस्ति। तस्य अर्थं पूर्व व्यवस्था इत्युक्ते स्वाभिधेयापेक्षा अवधि नियमः व्यवस्था इति भाष्यमस्ति। अर्थात् पूर्वादिशब्दानाम् अर्थनिर्णयार्थम् अवधि नियमाः अपेक्षिता। पूर्व दक्षिण पश्चिम उत्तर एतेषाम् अर्थज्ञानार्थं रेफरेन्स् पायिण्ट् इति एक स्पेसिफिक् पायिण्ट् अवश्यमस्ति। तेषां ज्ञानेन एव एतानि शब्दानाम् अर्थम् अस्माकं जानाति। उदाहरणं नागपुर इति देशः कुत्र इति पृच्छति चेत् वयं कथं वक्तुं शक्यते? परन्तु तद् द्वारकायाः पूर्वः अथवा भुवनेश्वरात् पश्चिमः अथवा दहल्यात् दक्षिणः अथवा रामेश्वरात् उत्तरः इति रेफरेन्स् पायिण्ट् वदामि चेत् अर्थं ज्ञातुं शक्यते। व्यवस्था पदस्य
इतोपि एकः अर्थः अस्ति यत् देशव्यवस्था कालव्यवस्था इति द्विधाः अस्ति। कालव्यवस्था इत्युक्ते अर्जुनः भीमाद् अवरः अथवा नकुलाद् पूर्वः इत्युक्ते अर्जुनस्य विषयं वयं ज्ञातुं शक्यते। तथैव कालिदासः भासाद् उत्तरः बाणाद् पूर्वः इति वदति चेदपि रेफरेन्स् ज्ञात्वा कालिदासः कः इति ज्ञातुं शक्यते। पूर्वपरा एतानि वाक्यानि दिक्वाचकः इति कारणेन तेषां सर्वदा स्त्रीलिङ्गरूपेण एव उच्यते, परन्तु विशेषणविशेषरूपेण वदति चेत् लिङ्गव्यवस्था रूपेण विशेषण विशिष्य यल्लिङ्गं यद्वचनं यद्विभक्ति तल्लिङ्गं तद्वचनं तद्विभक्ति यदि कारिकया विशेषणो विशेषम् एकलिङ्गेन एव वक्तव्यम्। व्यवस्था इति अहम् उक्तवान्। संज्ञा पूर्वपरावर व्यवस्था असंज्ञायाम् इति एकं पदं तत्र अस्ति। असंज्ञा इत्युक्ते एतत् न संज्ञा भवेयुः। संज्ञा इत्युक्ते नेम् आफ् ए पर्सन्। पूर्व इति एक मनुष्यस्य नाम अस्ति चेत् तस्य सर्वनाम गणे स्थापनीयः। एतत् देशविशेषं संज्ञारूपेण अपि अस्ति, परन्तु तस्य सर्वनाम संज्ञा न लभति। उदाहरणमस्ति उत्तरप्रदेशः। उत्तरप्रदेशः इति पदे उत्तर इति पदं दिशासूचकः नास्ति। उत्तरप्रदेशम् इति एकं वाक्यम् एतत् देशस्य संज्ञारूपेण अस्ति, तस्मात् सर्वनाम संज्ञा न भवति। अन्यद् रूपेण संज्ञारूपेण वदति चेत् दक्षिणागाधका इत्युक्ते स्किल्ड सिंगर् इति वक्तव्यः। स्किल्ड सिंगर् दक्षिणागाधका इति दक्षिणा इति दिशा वाचकः नास्ति, संज्ञावाचकः दक्षिणागाधकः। तत्रापि सर्वनाम संज्ञा वदति इति। एतत् गणसूत्रस्य संक्षिप्तेन अहं एतद् रूपेण वक्तुं प्रयत्नं करोमि। सर्वेषां मम नमस्कारः। यदा किञ्चित् shortcomings kindly bear. नमस्कारः। चिन्ता नास्ति, सम्यगेव उक्तं। सर्वे अंशाः प्रतिपादिताः। एवमेव अभ्यासं कृत्वा कृत्वा इतोपि परिष्कारः भवत्येव। तदर्थमेव अयम् अभ्यासः। स्वशब्दस्य अर्थाः सर्वनामसंज्ञा च इति अग्रिमः प्रश्नः। एतद्विषये एव केषाञ्चित् प्रश्नाः अपि आसन्। हेमा श्रीधर। You have to unmute yourself, Hema Sridhar. Champaka Lakshmi Bhagini. Yes, Bhagini. Namaste. Swashabdasya arthaha sarvanama sajñaha cha. Sarvagini sarvanamani iti sarvanama sajña sutram. Swashabdasya chatvaraha arthaha santi.
ज्ञाति धनम् आत्मा आत्मीयं च अज्ञाति धनाख्यायां ज्ञाति धन भिन्ने अर्थे सर्वनामसंज्ञा न भवति। ज्ञाति बन्धुः धनम् इत्युक्ते धनं सर्वं सो सर्वनामसंज्ञा न भवति। आत्मा आत्मीय इत्यर्थे सर्वनामसंज्ञा भवति। ज्ञाति बन्धुः इत्यर्थे स्वानां बन्धूनां परिचयं कारय तत्र सर्वनामसंज्ञा न। धनम् इत्यर्थे स्वे धने प्रीतिः समेषां भवति तत्र एव सर्वनामसंज्ञा न भवति। आत्मा इत्यर्थे स्वस्मिन् आत्मनि विश्वासः भवतु। आत्मीय इत्यर्थे स्वेषाम् आत्मीयानां वस्तूनां रक्षणं करणीयम्। उभयोः सर्वनामसंज्ञा भवति। तत्र एव भगिनी। सम्यक् सम्यक्। धन्यवादः। तत्र आत्मार्थे आत्मीयार्थे भेदः भवति। यथा इदानीम् आत्मार्थे स्वशब्दस्य प्रयोगः चेत् स्वस्य पुत्राः इति वक्तुं शक्यते। तत्र कथं ज्ञायते भिन्नम् इति? स्वस्य इति षष्ठी विभक्तिः अभेदसम्बन्धं बोधयति। स्वस्य स्वं भिन्नं पुत्राः भिन्नाः। अतः तत्र आत्मार्थे यदा प्रयोगः तदा स्वस्य पुत्राः इति षष्ठी विभक्तिः भवति। किन्तु यदा स्वे पुत्राः इति प्रयोगः तत्र स्वशब्दस्यैव आत्मीयाः स्वसम्बन्धी किञ्चित् वस्तु इति अर्थः। अत एव तत्र समानाधिकरण्यम् अस्ति। स्वे पुत्राः इत्यत्र स्वस्य पुत्राः इत्यत्र च भेदः अस्ति। कः भेदः इति चेत् स्वशब्दस्य अर्थे एव भेदः। स्वशब्दः यदि आत्मार्थे प्रयुज्यते तर्हि आत्मा भिन्नः पुत्राः भिन्नाः, अतः स्वस्य पुत्राः इति षष्ठी विभक्तिः भवति। यदा तु स्वशब्दस्य आत्मीय इति अर्थः, आत्मसम्बद्धं किञ्चित् तत् किं पुत्राः, तदा तु स्वशब्दस्य पुत्राणां च समानाधिकरण्यं भवति। अतः उभयत्र प्रथमा विभक्तिः भवति। तदा स्वे पुत्राः इति साधु। उभयं साधु, स्वस्य पुत्राः इति स्वे पुत्राः इति, तत्र स्वशब्दस्य अर्थः भिन्नः भवति। अग्रे गच्छामः। अद्य एतावदेव, किन्तु अयमेकः अंशः बहुभिः अपि पृष्टम्, अतः प्रायः इदम् उपयोगाय भवति। एकशब्दस्य बहवः अर्थाः, तत् कथं भवति, कथं प्रयोगः इत्यादि विषये बहुभिः पृष्टं। कदाचित् तु अवगमनं किञ्चित् क्लिष्टं भवति। पश्यामः। तत्र एके मुख्यान्यकेवलाः इति अमरकोशः अस्ति। एके, एकः एकौ एके इत्यत्र एकशब्दः भिन्नेषु अर्थेषु प्रयुज्यते। केषु अर्थेषु इत्यत्र अमरकोशः वदति मुख्य अन्य केवलाः इति। एतदतिरिच्य एकशब्दस्य संख्यावाचकत्वमपि अस्ति। अतः एवं चतुर्षु अर्थेषु कथं प्रयोगः भवति इति किञ्चित् उदाहरणं पश्यामः। आदौ प्रसिद्धः संख्यावाचकः वन् इत्यर्थः कुत्र भवति? प्रसिद्धः श्लोकः अस्ति वैराग्यशतके। एको रागिषु राजते प्रियतमा देहार्धधारी हरो नीरागेषु जनो विमुक्तललना संगो न यस्मात् परः। बहु उत्तमः श्लोकः भर्तृहरेः। तत्र एकः हरः राजते, तत्र एकत्व संख्या, अन्ये केऽपि तादृशाः न सन्ति, सः एकः अस्ति इति बोधयितुं तत्र तेन प्रयोगः क्रियते। So there is only one who is the who shines among ragis. कः अर्थः श्लोकस्य? हरः शिवः
एकः एव रागिषु राजते रागी रागः अस्य अस्ति इति रागी प्रियतमः इत्यर्थः लवर् तेषु एकः राजते हरः किमर्थं प्रियतमा देहार्धधारी सः प्रियतमायाः पार्वत्याः अर्धदेहं धरति there is no other person who loves his wife so much that they are both fused together, right? So ardhanarishwara atah saha ragi api asti kintu nirageshu jano vimuktalalana sango na yasmat paraha vimuktalalana sangaha janah, which is a sannyasi. Even those who have completely given up physical contact with a woman, nirageshu yasmat na paraha, is not greater than him in renunciation. So Bhartrihari is bringing out the fact that even though the hara has those two opposite aspects, he is the best among ragis and he is also the best among niragas, that is those who do not have any attachment. So if you are thinking of people who have attachment, then again he is the only one who stands out because he is one with his wife, whereas he is also the adyaha yatihi, right? So the greatest renunciate is also hara. In both cases he is the only one who remains as the example. इत्यर्थे वैराग्यशतके प्रयोगः. इतोपि अग्रे सन्ति अन्ये सर्वे जनाः तत्रापि न अत्रापि न मध्ये त्रिशङ्कवः इति कविः कथयति. So we can neither attain that excellence of love nor the excellence of renunciation इति. अत्र अस्माकं तात्पर्यं तु एकः एकः इत्युक्ते तत्र संख्यावाचकत्वम्, अन्यः कोऽपि नास्ति, एकः is one इत्यर्थः तत्र भाति सामान्यतः अर्थः. किन्तु मुख्यः इत्यर्थे एकशब्दस्य प्रयोगः अयमपि अत्यन्तं प्रसिद्धः श्लोकः, मालविकाग्निमित्रस्य मङ्गलश्लोकः अस्ति. एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यस्वयं कृत्तिवासाः. ईश्वरविषयकः एव अयमपि श्लोकः. यः स्वयं कृत्तिवासाः, कृत्तिः इत्युक्ते चर्म, गजचर्म कृत्तिः इत्युच्यते. कृत्तिः वासः नाम वस्त्रं, गजचर्माम्बरधरः शिवः. कीदृशः एकैश्वर्ये स्थितोऽपि, अत्र एकम् ऐश्वर्यं, तत्र मल्लिनाथः स्पष्टं कथयति एकं मुख्यम् अनन्यसाधारणम्. It does not mean that hara has a single aishwarya. It does not mean one aishwarya. It means the best among aishwarya. Aishwaryam nama kim? Ishwarasya bhavah. That the power is called aishwarya, and the best among powers is being the master of all the siddhis. There are ashta siddhayah santi. Anima, mahima, garima, laghima, praptihi, prakamyam, ishitvam, vashitvam. All these put together, they form the best or the most important among mastery. Aishwaryam nama mastery. So atra ekam aishwaryam ityatra, it does not mean he is the master of one. It means he has the best among all masteries or aishwaryas. एकं मुख्यम् अनन्यसाधारणम्, अन्यस्य कस्यापि नास्ति तादृशं मुख्यम् ऐश्वर्यं कस्य अस्ति? शिवस्य अस्ति. एकैश्वर्ये स्थितः प्रणत बहुफले, ये भक्ताः तेषां कृते यद्यद् वाञ्छितं
तत् सर्वमपि दातुं सः समर्थः तादृशं मुख्यम् ऐश्वर्यम् अस्ति चेदपि स्वयं कृत्तिवासाः सः स्वयं किं धरति चर्माम्बरमेव धरति even though he is the master of all the siddhis of the world, he is himself wearing only a skin garment. That is, he does not show his Aishwarya externally. It is the internal mastery. Ityarthe Kalidasena prayogaha. Tatra spashtam nyayate ekashabdasya sankhyavatsakatvam na. It does not mean one. It means the best or the most important kind of mastery. Tatra mukhyah ityarthah ekashabdasya drishyate. Anya ityarthah api ekashabdasya asti. Anye ityarthah athava kechana. So others or a few others ityarthe ekashabdasya prayogah asti. Tatra Shishupala-vadhe Maghah prayogam karoti. Atra bahuvachana prayogah api vishishtah. Eke samuhur balarenu samhatim shirobhirajñam apare mahibhritah. Eke mahibhritah. So eke iti mahibhritah ityasya visheshanam. Mahibhrit, mahibhritau, mahibhritah. Rajanah ityarthah अथवा पर्वताः इत्यपि अर्थः तस्मिन् श्लोके श्लेषः अस्ति महीभृतः इत्युक्ते राजानः पर्वताः इत्यर्थद्वयम् अपि स्वीकरोति एके महीभृतः इत्युक्ते अन्ये केचन अथवा केचन पर्वताः केचन राजानः इत्यर्थे शिशुपालवधे प्रयोगः अस्ति अत एव तत्र बहुवचनान्तत्वम् अपि अस्ति अयं प्रयोगः बहुत्र दृश्यते शास्त्रे विशिष्य व्याख्यानेषु यदा मतभेदं प्रदर्शयन्ति तदा इत्येके अन्ये केचन एवं वदन्ति इत्यर्थे एवं प्रयोगः क्रियते अन्यदपि उदाहरणम् अस्ति धातुपाठे श्नुसु इति धातुः अस्ति श्नुसु अदने इति अर्थः दीयते अदनं नाम भक्षणम् इत्यर्थः सः धातुः तस्मिन् अर्थे अस्ति इति उक्त्वा आदाने इति एके अन्ये वदन्ति श्नुसु अदने इति यदुक्तं सः ग्रन्थकर्तुः अभिप्रायः अन्ये किं वदन्ति अत्र अदने इति न आदाने आदानं नाम स्वीकरणम् आदाने इति एके केचन अन्ये केचन वदन्ति अस्य धातोः अर्थः आदाने इति अदर्शने इति अपरे इतोपि अन्ये केचन वदन्ति अस्य धातोः अर्थः श्नुसु अदर्शने इति भवेत् इति so when they are documenting the differences of opinion so some say like this some others say like this few others say like that so in such contexts the word eke is used in bahuvachana very popularly केवलाः इत्यपि अर्थः एकशब्दस्य अस्ति केवलः इत्युक्ते असहायः he is bereft of a companion इत्यर्थे एकशब्दस्य प्रयोगः अस्ति तत्र उत्तररामचरिते प्रयोगः क्रियते एकः सम्प्रति नाशितप्रियतमः तामेव रामः कथम् इत्यादि श्लोकः नाशितप्रियतमः प्रियतमां नाशयित्वा इदानीम् एकः केवलः असहायः अवशिष्टः अस्ति so there is a subtle difference between saying one and saying lonely right there is even in English there is a subtle difference tatra yatra अन्ये भवेयुः किन्तु न सन्ति सः केवलः एकः अवशिष्टः अस्ति इति अर्थः भासते
तत्रापि एकशब्दस्य प्रयोगः क्रियते। एते अर्थाः अमरकोशे दीयन्ते, किन्तु एते एव अर्थाः इत्यपि न। एकः अन्यः प्रसिद्धः श्लोकः अस्ति, मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम् इति सुभाषितमस्ति। मनस्यन्यद् वचस्यन्यत् कर्मण्यन्यद् दुरात्मनाम् इति। अत्र एकशब्दस्य कः अर्थः? एतेषु इदानीम् अस्माभिः चत्वारः अर्थाः दृष्टाः। संख्यावाचकत्वम् अस्ति, मुख्यवाचकत्वम्, अन्यवाचकत्वं, केवल अथवा असहायवाचकत्वम् अस्ति। तेषु कोऽपि अर्थः अत्र युज्यते वा? मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम्। मनसि एकम् अस्ति इत्युक्ते एकमेव अस्ति इति वा? अन्यत् किमपि इत्युक्ते देयर इस् ओन्ली वन थॉट इत्यर्थः भवति वा? न भवति किल। there can be multiple thoughts, so it does not mean that there is one as a sankhya vachaka there. That is unlike, say, when you have dhyana, right? So dhyane tu eka eva chintanam bhavati. So there is no other thoughts, there is only one thought. But this does not mean that there is a single thing in mind, right? Mukhyaha ityarthaha api na sangachate. It does not mean that he is thinking of something important. Anyaha, he is thinking something else. Sopi arthaha na bhavati. Kevala arthaha bhavati va? Asahayatvam. Anyat kimapi nasti ekameva shishtam ityapi arthaha na bhavati. Kaha arthaha tarhi atra? Samyak. Samanata ityarthaha asti. Samanam, it means the same. It is the same in the mind, the same in the words, and the same in the action. So, saha arthaha api asti. Kila. Etatu spashtam avagamyate. Ekashabdasya atra samanam ityarthaha. Unity of thoughts, deeds, and actions. Exactly. Tadeva uchyate. Tarhi kaha arthaha? Ekashabdasya itopi bahavaha arthaha santi. अन्यः एकः प्रसिद्धः श्लोकः अस्ति, अस्य मूलं न ज्ञायते। एके मुख्यान्यकेवलाः इति अमरकोशे दीयते, किन्तु अन्येषु कोशेषु एकः प्रसिद्धः श्लोकः एषः। एकः अन्यार्थे प्रधाने च प्रथमे केवले तथा साधारणे समाने अल्पे संख्यायां च प्रयुज्यते. So this shloka lists 8 different meanings in which the word eka is used. So anyaha we have seen, pradhanaha the most important or mukhya, prathama the first, kevalaha is lonely or left alone ityarthaha, sadharanaha that which is ordinarily or commonly seen, samanaha unity or equal, that is the meaning which we saw in manasyekam vachasyekam, alpaha a few ityarthe sankhyaavachakatve. एवं बहुषु अर्थेषु एकशब्दस्य प्रयोगः विद्यते. अत्र सर्वेषाम् अर्थानाम् उदाहरणानि मया न दीयन्ते, किन्तु इतः परं यदा यदा काव्येषु कुत्रापि एकशब्दस्य प्रयोगः दृश्यते तत्र किं स्यात्. So many of these are subtle, emphasis based on the context, right? So बहवः अर्थाः तत्र प्रसङ्गम् आश्रित्य स एव अर्थः इति भाति. So understanding these multiple meanings, it will make us appreciate the language so much more. So eka is a very common word, and probably very common, right? I mean, the meaning we would say one. To say that eka means one is very simple, but it is not such a simple word. It carries a lot of connotations. अतः यथा यथा वयं भाषां पठामः, व्याकरणं पठामः, भाषायाः
पवर् इतोपि सम्यक् अवगम्यते इति दर्शयितुमेव अयं प्रयासः. So you can try and find out if you have other examples where you can feel or you can understand that eka has one of these meanings. You can share. Atra adya samapayamah. एकशब्दस्य नैके अर्थाः. सम्यक्. उत्तमम्. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं. पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्